छात्राः, अद्य वयम् आचार्य उत्तरार्धस्य भारतीय धर्मदर्शन नाम्नः प्रश्नपत्रस्य अन्तर्गतं तर्कभाषायाः प्रमाणविषयकं पाठ्यांशस्य अध्ययनं कुर्मः। तत्रापि प्रत्यक्षप्रमाणस्य एव विवेचनम् अत्र भवति। न्यायदर्शनस्य षोडश पदार्थेषु प्रमाणं प्रथमम्। तत्र किं नाम प्रमाणम्? अत्र केशवमिश्रेण प्रमाणस्य लक्षणं प्रदत्तं। प्रमाकरणं प्रमाणम्, प्रमायः करणं प्रमाणम्। का पुनः प्रमा? यथार्थानुभवः प्रमा, अर्थात वास्तविकानुभवः, तथ्यानां यथारूपं ज्ञानमेव यथार्थानुभवः। अत्र अनुभवपदस्य ग्रहणात् स्मृतेः निरासः जातः। यथार्थपदस्य ग्रहणात् संशय विपर्य तर्क ज्ञानानां निरासः जातः। लक्षण परीक्षा। लक्षणं तु अतिव्याप्ति दोषरहितं भवितव्यम्। अतिव्याप्तिदोषस्तु लक्षणस्य लक्षितातिरिक्त पदार्थेषु अन्विति, यथा श्रृङ्गित्वं गोत्वम्। अत्र श्रृङ्गित्वं गोत्वस्य लक्षणं वर्तते, किन्तु लक्षणमिदं दोषयुक्तम्। यतोहि श्रृङ्गित्वम् अन्येषु पशुषु अपि विद्यते, अतः एतद् लक्षणम् अतिव्याप्तिदोषयुक्तम्। अन्यच्च अव्याप्तिदोषस्तु लक्षणस्य लक्षित पदार्थे अपि अन्वित्याभावः, यथा गोत्वं शाबलेयत्वम्। अत्र शाबलेयत्वम् इति लक्षणं सर्वेषु गोषु अपि न विद्यते, यतोहि बहुषु गोषु अन्यानि वर्णानि, बहुषु गोषु शाबलत्वं न प्राप्यते। अतः एतत् लक्षणमपि दोषयुक्तम्। अत्र यथार्थपदस्य प्रमायः लक्षणे यथार्थपदस्य अग्रहणात् संशय विपर्यादीनां प्रमायः लक्षणे अन्वितिः भविष्यति। अतः प्रमायः लक्षणे यथार्थपदस्य ग्रहणम् आवश्यकं विद्यते। यदि यथार्थः प्रमा इति प्रमायः लक्षणं भवेत्, तर्हि अनुभवपदस्य ग्रहणात् लक्षणस्य अतिव्याप्तिः स्मृतौ अभवत्। अतः स्मृतेः निराकरणाय अनुभवपदस्य ग्रहणम्, अतः प्रमायः लक्षणं निर्दुष्टम्। यः पदार्थः यादृशः तस्य तादृशरूपेण ग्रहणमेव यथार्थ ज्ञानम् अथवा प्रमा विद्यते। ज्ञानस्य अपि भेदद्वयम्, अनुभवः स्मृतिश्च। ज्ञानं द्विविधम्, अनुभवः स्मृतिश्च। अज्ञात विषयस्य ज्ञानम् अनुभवः। केशवमिश्रः कथयति यत् अनुभवो नाम स्मृति व्यतिरिक्तं ज्ञानम्। स्मृति व्यतिरिक्तं यत् ज्ञानं भवति तद् अनुभवः। ज्ञात विषयं ज्ञानं स्मृति। पूर्वं यस्य अज्ञात विषयस्य अनुभवः अभवत्, पुनश्च तस्य ज्ञानं स्मृतिः विद्यते, अथवा संस्कारजन्यं ज्ञानं स्मृति, यतोहि स्मृतेः कारणं संस्कारस्य उद्बोधः वर्तते। सारणीमाध्यमेन ज्ञानं द्विविधम्, अनुभव स्मृतिश्च। अनुभव पुनः द्विविधः, यथार्थ अयथार्थ। यथार्थानुभवस्य चत्वारः भेदाः, प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः। अयथार्थ ज्ञानस्य संशयः, विपर्यः, तर्कः, भेदः। स्मृति द्विविधा, यथार्थ अयथार्थश्च। किं नाम करणम्? पूर्वमुक्तं प्रमाकरणं प्रमाणम्। तर्हि किं करणं? साधकतमं करणं। यत् कारणम् अतिशयितं साधकं भवति तदेव करणं भवति। अतः प्रमायाः साधकतमं कारणं प्रमाणं विद्यते। समवायि असमवायि निमित्त कारणेषु यदेव सातिशयं तदेव करणम्।
इति प्रमाणस्य सामान्य लक्षणम्। अत्र केशवमिश्र कथयति यत् प्रमायः करणं प्रमाणं तर्हि तस्य फलं किम्? यतो हि करणं फलवत्त्वं भवति। समाधानम् अस्ति प्रमेव फलम् अथवा साध्यं वर्तते। यथा छिदाकरणस्य परशो छिदेव फलम् अस्ति। वृक्षस्य छेदनाय परशुः करणरूपेण प्रयुज्यते। परशु करणरूपेण प्रयुज्यते। तस्य परशोः फलं किम्? वृक्षस्य छेदनम्। यथा छेदन कार्यस्य करणं पशु विद्यते तस्य फलं छेदनमेव वर्तते, तथैव प्रमेव प्रमाणस्य फलम्। प्रमाया बहूनि कारणानि विद्यन्ते। प्रमाया बहूनि कारणानि कानि? प्रमाता प्रमेयः च, किन्तु इंद्रिय सन्निकर्षं विना प्रमाया उत्पत्तिर् न जायते। इंद्रिय संयोगे सति अविलंबेन प्रमोत्पत्तिर् जायते। अतः इंद्रिय संयोगादिरेव करणम्। यतो हि साधकतमं करणमिति करणस्य लक्षणं तथा च प्रमात्री प्रमेयादिषु इंद्रिय संयोगमेव साधकतमम्, अतः तदेव प्रमायः करणम्। तानि च प्रमाणानि कानि? तानि च प्रमाणानि चत्वारि सन्ति। न्यायसूत्रे गौतमेन उक्तं प्रत्यक्षानुमानोपमान शब्दः प्रमाणानि। अर्थात प्रमाणानि चत्वारि सन्ति। प्रत्यक्षम्, अनुमानम्, उपमानम्, शब्दश्च। प्रत्यक्षम् अक्षम् अक्षं प्रति प्रत्यक्षम् इति प्रत्यक्षस्य सामान्य अर्थः। अथवा प्रतिगतम् अक्षम् एव च अक्षस्य प्रतिविषयं वृत्तिः प्रत्यक्षम्। अर्थात प्रत्येकेन विषयेन सह इंद्रियस्य योगः प्रत्यक्षं विद्यते। यदा इंद्रियं विषयेन सह संयुज्यते तदा विषयस्य यद् ज्ञानं जायते तत् प्रत्यक्षं विद्यते। यथा यदा प्रत्यक्षस्य अर्थः ज्ञानं भवति तदा व्युत्पत्तिर्भवति। अक्षम् अक्षं प्रतीत्योत्पद्यते अथवा प्रतिगतम् आश्रितम् अक्षम्, अर्थात तद् ज्ञानं यत् इंद्रियेण प्राप्यते। न्यायसूत्रे अपि वृत्त्याम् उक्तं यत् अक्षस्य अक्षस्य प्रतिविषयं वृत्तिः तु सन्निकर्षो ज्ञानं वा। केशवमिश्रेण प्रत्यक्ष प्रमाणस्य लक्षणम् उक्तं साक्षात्कारी प्रमाकरणं प्रत्यक्षम्। साक्षात्कारी प्रमा तु सैव या इंद्रियजा। अतः पदार्थस्य साक्षात्कारी प्रमायः करणं प्रत्यक्षं विद्यते। साक्षात्कारी प्रमा तु सा या इंद्रियेभ्यः जातः। अस्मादेव कारणात् न्यायसूत्रे प्रत्यक्षस्य लक्षणम् उक्तम् इंद्रियार्थ सन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेशम् अव्यभिचारी व्यवसायात्मकं प्रत्यक्षम्। अत्र व्यभिचारी पदस्य प्रयोगः अप्रमायः निरासाय जातः। अव्यपदेश्य व्यवसायात्मक पदयोः प्रयोगः निर्विकल्पक सविकल्पक प्रत्यक्षाय अभवत्। अर्थात यथार्थः निश्चयात्मकं ज्ञानं प्रत्यक्षम् अस्ति। अन्नं भट्टेन प्रत्यक्षस्य लक्षणं कृतं तत्र प्रत्यक्ष ज्ञानकरणं प्रत्यक्षम् अथवा तथा च इंद्रियार्थ सन्निकर्षजन्यं ज्ञानं प्रत्यक्षम्। यदा इंद्रियेण सह अर्थस्य सन्निकर्षः जातः तदा प्रत्यक्षं ज्ञानं जायते। अथवा ज्ञानाकरणकं ज्ञानं प्रत्यक्षम्। प्रत्यक्षाय पूर्व ज्ञानस्य आवश्यकता न भवति। यथा अनुमिति ज्ञाने व्याप्ति ज्ञानस्य, शाब्दबोधे शाब्द ज्ञानस्य, उपमिति ज्ञाने सादृश्य ज्ञानस्य आवश्यकता भवति। प्रत्यक्षे प्रमाणे प्रमाणाय प्रमया च प्रत्यक्ष पदस्य एव प्रयोगः भवति। प्रमाणमपि प्रत्यक्षं ज्ञानमपि प्रत्यक्षम्, अतः द्वयोः पदयोः प्रत्यक्ष पदस्य एव प्रयोगः भवति। सांख्यकारिकायाम् उक्तं प्रतिविषयाध्यवसायो दृष्टम्। विषयं विषयं प्रति वर्तते अनेन इंद्रियाणि प्रति विषयम्। तस्मिन् अध्यवसाय तदाश्रितो बुद्धि व्यापारः। प्रत्यक्षे शब्दत्रयः प्रत्यक्ष प्रमायः ज्ञानाय शब्दत्रयस्य
अर्थ ज्ञानम आवश्यकम। इंद्रियम प्रत्यक्ष प्रमायाः मुख्य साधनं करणं च इंद्रियम अस्ति। न्याय दर्शने घ्राण रसना चक्षु त्वक् श्रोत्राणि पंच ज्ञानेन्द्रियाणि बाह्य पदार्थानां ज्ञाने साधनानि सन्ति। अर्थः प्रत्यक्ष प्रमाणे अर्थ शब्दस्य तात्पर्यमस्ति ज्ञेय पदार्थः। अतः भावात्मक पदार्थः अत्र समाविष्टः। सन्निकर्षः इंद्रिय ज्ञेय पदार्थयोः सम्बन्धः सन्निकर्षः। येन ज्ञेय पदार्थस्य प्रत्यक्ष ज्ञानं जायते। सन्निकर्ष विषये अग्रे जानीमः। प्रत्यक्षस्य भेदः। प्रत्यक्षं द्विविधं निर्विकल्पकं सविकल्पकं च। यथा तु केशव मिश्रः निगदति सा च द्विधा सविकल्पक निर्विकल्पक भेदात्। सविकल्पकं प्रत्यक्षं नाम जात्यादि योजना सहितं सविकल्पकम् अर्थात यस्मिन् पदार्थस्य स्वरूपस्य प्रतीति पूर्वकेण तस्य नाम जात्यादीनां च बोधः जायते तद् ज्ञानं सविकल्पकम्। यथा घटपटादीनां प्रतीति तस्य नाम जात्यादिना सह जायते निकटतः पदार्थस्य वैशिष्ट्यं ज्ञायते तदेव सविकल्पकं प्रत्यक्षम। सविकल्पक प्रत्यक्ष वो होता है जिसमें विषय का नाम जाति रूप इत्यादि से युक्त ज्ञान होता है। जैसे राम आ रहा है, यहाँ राम का जो पूरा स्वरूप है वो हमारे सामने स्पष्ट होता है, इसलिए उसे हम सविकल्पक प्रत्यक्ष कहते हैं। निर्विकल्पक प्रत्यक्षम नाम जात्यादि योजनाहीनम वस्तु मात्रावगाहि किंचिदिदम इति ज्ञानम निर्विकल्पकम ज्ञानम अस्ति। यदा कोऽपि पदार्थः दृश्यते तदा आभासः जायते किंचित् अस्ति इति। इदमेव निष्प्रकारकं ज्ञानं निर्विकल्पकं प्रत्यक्षम् अस्ति। प्रत्यक्षस्य त्रिविधं करणम् उक्तम्। द्विविधस्य प्रत्यक्षस्य करणं त्रिविधं। कदाचित् इन्द्रियं यदा निर्विकल्पक रूपा प्रमा फलं भवति तदा इन्द्रियं करणं भवति। तथा च इन्द्रियार्थ सन्निकर्षः अवान्तर व्यापारः भवति। यथा हि आत्मा मनसा संयुज्यते मन इंद्रियेण इंद्रियम अर्थेन। इंद्रियाणां स्वभावः पदार्थानां प्रकाशनं विद्यते अतः वस्तुं प्राप्य प्रकाशयति। ततो अर्थ सन्निकृष्टेन इंद्रियेण निर्विकल्पकं ज्ञानं जायते। तस्य ज्ञानस्य इंद्रियं करणं यथा छिदाया इव परशु। इंद्रियार्थ सन्निकर्षः अवान्तर व्यापारः यथा छिदाकरणस्य परशोरिव दारु संयोगः। निर्विकल्पकं ज्ञानं फलं भवति यथा परशोरिव छिदा। पुनः इंद्रियार्थ सन्निकर्षः कदा करणं यदा निर्विकल्पकानन्तरं सविकल्पकं नाम जात्यादि योजनात्मकं डित्थोऽयं रामोऽयं विशेषण विशेष्यावगाहि ज्ञानम् उत्पद्यते तदा इंद्रियार्थ सन्निकर्षः करणं भवति। निर्विकल्पकं ज्ञानम् अवान्तर व्यापारः भवति। सविकल्पकं ज्ञानं फलं भवति। पुनः ज्ञानं कदा करणं यदा सविकल्पक ज्ञानान्तरं हानोपादानोपेक्षा बुद्धयो जायन्ते तदा निर्विकल्पक ज्ञानं करणं भवति। सविकल्पक ज्ञानम् अवान्तर व्यापारः हानादि बुद्धय फलं भवति। अत्र अवान्तर व्यापारः शब्दः बहुशः प्रयुक्तः। तर्हि तस्य लक्षणं तज्जन्यस्तज्जन्यजनको अवान्तर व्यापारः अर्थात करणात् जन्यः तत्करणात् जन्यस्य जनकः स अवान्तर व्यापारः। यथा कुठारजन्यः कुठारदारु संयोगः कुठारजन्यः छिदाजनकः। अर्थात अत्र कुठारदारु संयोगः कुठारेण जायते तदेव संयोगः छिदाया जनकः अतः कुठारदारु संयोगः अवान्तर व्यापारः। प्रत्यक्षस्य अन्ये अपि भेदाः प्राप्यन्ते। लौकिकं प्रत्यक्षम् अलौकिकं प्रत्यक्षं च। लौकिक प्रत्यक्षे सविकल्पकं निर्विकल्पकं च प्रत्यक्षं भवति। अलौकिके सामान्य लक्षणं ज्ञान लक्षणं योगजं प्रत्यक्षं। सामान्य लक्षणं प्रत्यक्षं तु यथा घटस्य ज्ञानात् घटत्वस्य ज्ञानम्। एकवारं यदि घटस्य ज्ञानं जायते तर्हि तद्गत घटत्व जातेः ज्ञानं भवति। तदनन्तरं सर्वेषां घटानां ज्ञानं सामान्य लक्षणं भवति। ज्ञान लक्षणम् एकस्य ज्ञानात् अपरस्य ज्ञानम्।
यथा चंदनम वीक्ष्य सुगंधस्य ज्ञानम। दर्शनम तो चंदनस्य जातः, किंतु चंदनगत सुगंधस्य अपि ज्ञानम तेन सह एव जातः। योगजम, योगिनाम अतिमानवीय शक्तितः जातं ज्ञानम योगजम प्रत्यक्षम। योगिनः त्रिकालज्ञः विद्यन्ते, तेषां ज्ञानम प्रत्यक्षम विद्यते। षड्विध सन्निकर्ष पूर्वम आगतः सन्निकर्षः। तर्हि सन्निकर्षः कतिविधः? षड्विधः। इंद्रियार्थयो य सन्निकर्षः साक्षात्कारी प्रमा हेतु स षड्विधः। यदा चक्षुषा घट विषयं ज्ञानं जायते तदा चक्षुरिन्द्रियं घटो अर्थः अनयो सन्निकर्षः संयोगः। अयुत् सिद्ध्या भावात् चक्षुषा संयुक्ते घटे संयोगः एव, यतो हि द्वयो पार्थक्याद् अपि द्वयो अस्तित्वं विद्यते। चक्षु के द्वारा घट का जो ज्ञान है वो संयोग सन्निकर्ष के माध्यम से होता है, क्योंकि चक्षु घट से संयुक्त होती है और उसके माध्यम से घट का ज्ञान होता है। इन दोनों का संबंध संयोग इसलिए है क्योंकि इसमें अयुत सिद्धत्व का अभाव है। अयुत सिद्ध जैसे हम पहले पढ़ चुके हैं, अयुत सिद्ध उन दो वस्तुओं में होता है जो अपने विनाश तक एक दूसरे पर आश्रित होकर के रहती हैं। लेकिन यहाँ पर चक्षु और घट के अलग होने पर भी दोनों में से किसी का भी विनाश नहीं होता है, दोनों अपना अपना अस्तित्व पृथक पृथक रखती हैं, इसलिए यहाँ पर संयोग संबंध या संयोग सन्निकर्षी इनका कहलाता है। संयुक्त समवाय यदा चक्षुरादिना घटगत रूपादिकं गृह्यते तदा चक्षुरिन्द्रियं घट रूपमर्थ अनयो सन्निकर्षस्तु संयुक्त समवायः। यतो हि चक्षु संयुक्ते घटे रूपम समवाय संबंधेन विद्यते। इसी को हम इन दोनों को चित्र के माध्यम से भी समझ सकते हैं। नेत्र चक्षु जो है वो घट से संयुक्त हुए तो यहाँ संयोग सन्निकर्ष हुआ। घटगत समवाय संबंध से विद्यमान रूप का जब नेत्र को ज्ञान होता है तो संयुक्त समवाय हुआ। संयुक्त संवेत समवाय यदा चक्षुषा घट रूप संवेतम रूपत्वादि सामान्यम गृह्यते तदा चक्षुरिन्द्रियम रूपत्वादि सामान्यम अर्थः अनयो सन्निकर्षः संयुक्त संवेत समवाय। घटेन संयुक्ते घटे रूपम संवेतम रूपे रूपत्व जाति समवाय संबंधेन विद्यते, अतः संयुक्त संवेत समवाय एव सन्निकर्षः। यतो हि चक्षु संयुक्ते घटे रूपम संवेतम रूपे च रूपत्वं संवेतम, अतः संयुक्त संवेत समवाय सन्निकर्षः। समवायः यदा श्रोत्रेन्द्रियेण शब्दो गृह्यते तदा श्रोत्रम इंद्रियम शब्दो अर्थः अनयो सन्निकर्षः समवाय एव। यतो हि कर्ण शष्कुल्यवच्छिन्नं नभं श्रोत्रम श्रोत्रस्य आकाशात्मकत्वात् शब्दस्य आकाश गुणत्वात् गुणगुणिनोश्च समवाय। श्रोत्र जो है वो हमारे चेहरे के ऊपर बना हुआ ये कर्ण शष्कुल्य वाला स्थान ही नहीं है, इससे अवच्छिन्न जो अवकाश है, खाली स्थान है, वह आकाश ही श्रोत्र कहलाता है और उसी के अंदर शब्द विद्यमान रहता है, क्योंकि शब्द आकाश का गुण है और गुण और गुणी का संबंध जो है वो समवाय होता है। ये हम पूर्व में कारण प्रकरण के अंदर पढ़ चुके हैं। अतः यहाँ इन दोनों का सन्निकर्ष समवाय सन्निकर्ष। इसी को चित्र के माध्यम से संयुक्त संवेत समवाय और समवाय संवेत समवाय यदा शब्द संवेतम शब्दत्वादिकम सामान्यम श्रोत्रेन्द्रियेण गृह्यते तदा श्रोत्रम इंद्रियम शब्दत्वादि सामान्यम अर्थः अनयो सन्निकर्षः संवेत समवाय। श्रोत्रे संवेते शब्दे शब्दत्वं समवाय संबंधेन विद्यते। श्रोत्र संवेते शब्दे शब्दत्वस्य समवायात् यदा चक्षु संयुक्ते भूतले घटाभावो गृह्यते इह भूतले घटो नास्ति इति तदा विशेष्य विशेषण भावः संबंधः। चक्षु संयुक्तस्य भूतलस्य घटाद्यभावो विशेषणं भूतलं विशेष्यम्। अत्र विशेषण विशेष्य भाव सन्निकर्षे अस्मादेव कारणात् विद्यते यत् भूतले घटः नास्ति। अत्र भूतल घट रहितं भूतल विशेषणं विद्यते और चक्षुणा घट रहितं भूतलम् एव संयुज्यते, अतः विशेष्य विशेषण भाव सन्निकर्षः विद्यते। अस्य एव संवेत समवायस्य चित्र माध्यमेन प्रकटीकरणं विशेषण विशेषण भाव सन्निकर्षस्य
चित्रमाध्यमेन प्रदर्शनं षड्विध सन्निकर्षः सारणीमाध्यमेनापि ज्ञातव्यः। संयोगः चक्षु प्लस घटः, संयुक्त समवाय चक्षु प्लस घटः घट रूपम, संयुक्त संवेद समवाय चक्षु प्लस घटः घट रूपम घट रूपत्व रूपत्वं च। समवायः श्रोत्रं शब्दः, संवेद समवायः श्रोत्रं शब्दः शब्दत्वं, विशेषण विशेष्य भावः चक्षुः प्लस घटाभाववत् भूतलम् इति। पुनश्च संक्षिप्त रूपेण श्लोक माध्यमेन ग्रंथकारेण प्रत्यक्ष प्रमाणस्य विवेचनं प्रतिपादितम्। अक्षजा प्रमितिर्द्वेधा, अक्षजा इंद्रियेभ्य जातः प्रमिति प्रमाणं द्विविधा, सविकल्पकं निर्विकल्पकं च। करणं त्रिविधं, तस्य करणं त्रिविधं, इंद्रियं सन्निकर्षं ज्ञानं च, अवंतर्व्यापारं ज्ञानं च। तस्य सन्निकर्षश्च षड्विध, सन्निकर्ष 6 प्रकार का। घट तन्नील, नीलत्व, शब्द शब्दत्व, अभाव समवायौ च ग्राह्या संबंध षटकतः इति प्रत्यक्षम्। अनेन प्रकारेण केशव मिश्रेण तर्क भाषायां चतुर्षु प्रमाणेषु प्रत्यक्ष प्रमाणस्य विवेचनं कृतम्। इदं विवेचनं छात्राणां कृते उपयोगी विद्यते इति मे मतिः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।